जय जय श्री राधे, जय जय श्री राधे, जय जय श्री राधे। वृंदावन बिहारी लाल की जय। श्रीमन्नारायणाय नमः। लक्ष्मी नारायणाभ्याम नमः। माता महालक्ष्मी नमः। माता महालक्ष्मी नमः। गणपतये नमः। गणेशाम्बिकाभ्याम नमः। आइए, आप सभी से मेरा अनुरोध है, निश्चित रूप से मेरे साथ जुड़िए। पूजन कार्य में मैं अब लग रहा हूँ। आज भाई दीपावली है, 20 तारीख है और इस परिवेश में महालक्ष्मी का और गणेश का पूजन भाई हर सनातनीय व्यवस्था वाले लोगों के लिए बनता है। इसलिए आप सब मेरे साथ आइए, जुड़िए। अब पूजन कार्य प्रारंभ कर रहा हूँ, जो कि मेरे पैतृक ग्राम तुर्कतेलपा अरवल बिहार में संपादित हो रहा है। ठाकुर जी के आश्रय में देखिए, ये ठाकुर जी का आश्रय है, जहाँ माता लक्ष्मी और श्री यंत्र आदि और पूर्व के परसाल वाले पुराने मूर्ति भी यहीं रखे हुए हैं और सबका पूजन होगा यथा साध्य यथा शक्ति। तो आप सब भी मेरे साथ आइए, जुड़िए और निश्चित रूप से आप भी इस पूजन का एक भागी बनिए, पुण्य को प्राप्त कीजिए। माता लक्ष्मी आप सबों के ऊपर प्रसन्न रहें, आप सबों को कृतार्थ करें, इसी भाव से अब मैं प्रारंभ कर रहा हूँ पूजन कार्य। किया मूर्ति तो भाई नहीं दिखाई पड़ेगा ना। थोड़ा लाइट कम है इसलिए अंधेरा लग रहा है, यहाँ वोल्टेज की थोड़ी कमी है इसलिए लाइट नहीं मिल पा रहा है। चलिए कोई बात नहीं है, सर ठाकुर जी की कृपा है। तो आइए हम लोग आगे बढ़ें। सबसे पहले जलपात्र करण करें, जिसमें कुछ आवश्यक वस्तुओं को डाल दिया। अभी अक्षरादि अक्षतादि पुष्पादि जो कुछ भी है जलपात्रकरण के लिए। ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले अस्मिन् सन्निधं कुरु। गंगादि सर्वतीर्थेभ्यो नमः, गंगादि सर्वतीर्थेभ्यो नमः, गंगादि सर्वतीर्थेभ्यो नमः। अब इसमें एक आम का पल्लव एक पत्ता डाल देंगे, थोड़ा चला देंगे। ओम गंगे च जमुनी चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले अस्मिन् सन्निधं कुरु। अब ओंग पवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा जह अस्मरेत् पुंडरीकाक्ष स बाह्याभ्यन्तरः शुचि। पुंडरीकाक्ष पुनातु, पुंडरीकाक्ष पुनातु, पुंडरीकाक्ष पुनातु। ये बात तो तय है कि निश्चित रूप से पुंडरीकाक्ष का नाम लेने मात्र से और जल के साथ ही यदि छिड़काव करते हुए, जल का छिड़काव करते हुए पुंडरीकाक्ष का नाम लिया जाता है तो महाराज जी बाह्यांतर सूची, अंदर बाहर सब के सब शुद्ध हो जाते हैं। तो इसी हिसाब से हम लोग आगे बढ़ें। तो अब चंदन लगाया जाए। चंदनम वंदिते नित्यम पवित्रम पापनाशनम आपदा हरते नित्यम लक्ष्मी वसतु सर्वदा। चंदनम वंदिते नित्यम, चूंकि पौरोहित्य कर्म करने के लिए कोई मेरे साथ अभी है नहीं, इसलिए मुझे स्वयं पौरोहित्य कर्म का भी कार्य करना है, पूजन करना है। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम ऐं ह्रीं क्लीं चामुण्डै विच्चे ओं ग्लौं हौं क्लीं जुं सः ज्वाले ज्वाले ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डै विच्चे ज्वल हं सं लं छं फट् स्वाहा। नमः संभवाय च मयभयाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमस्ते रुद्रमन्यव उतोतीखवे नमः बाहुभ्याम ते नमः। ओम सशंख चक्रम सक्रीट कुंडम सपीत वस्त्रम सरसीलोचनम सहार वक्षस्थलकौस्तुभिश्रियम नमामि विष्णु शिरसा चतुर्भुजम विष्णुवे नमः। नारायणाय नमः नारायणाय नमः नारायणाय नमः नारायणाय नमः। ओम नमः परमात्मनै नमः। ओम नमः परमात्मनै नमः। अब हम लोग स्वस्ति वाचन करें। स्वस्ति वाचन में हम प्रारंभ कर रहे हैं अनुभद्रा से। विलंब तो होगा पूजन में जरूर, लेकिन जब पूजन में बैठे हुए हैं भाई तो विधि विधान से तो पूजन होनी चाहिए। तो आइए। ओम आनो भद्रा क्रतवो यन्तु विश्वतो दब्धा सो अपरितासो उद्विदः। आनो भद्रा क्रतवो यन्तु विश्वतो दब्धा सो अपरितास उद्विदः। देवानो यथा सदमेद्वृधे असन्ना प्रायुवो रक्षितारो दिवे दिवे। देवानां भद्रा सुमतिरिजूयतां देवानां रातिरभिन्नो निवर्तताम देवानां शक्यमुपसेदिमा वयं देवानयायुः प्रतिरन्तु जीवसे। तान् पूर्वयानि विदाहुमहे वयं भगमदितिं दाक्षमास्त्रिदम्। ॐ अर्यमणं ॐ अर्यमणं सोममाश्विना सरस्वतीना सुभगा मयास्करत। तन्नो वातो मयो भुवातु भेषजं तन्माता पृथिवी तत्पिता देवो। तद्रावाणः सोमसुतो मयो भवत्तदाश्विना सुनुतं धिष्णया जुवं मा तमिशानं जगतस्तु सस्पतिन्दियं जिनमवसेहुमहे वयं मा पुखानो जथा वेदसामसद्वदे राक्षिता पायुरब्धा स्वस्तये। स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृषदस्वा मरुतः पृश्निमातरः सुवञ्जायमानो विदते सुजग्मय अग्निरजिहवा मनवः सूरचक्षसु विश्वे नो देवाय वसागमन्य। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गै तुष्टुवाग्ंसस्तनूभिरभ्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा न चक्राजरसं तनूनाम पुत्रा स्वजात्र पितरो भवन्ति मानो मध्यारिरेकता जुर्गन्तौ अदितिरद्यौरदितिरन्तरिक्ष मदितिरमाता स पिता स पुत्रः विश्वदेवा अदितिः पञ्चजन अदितिर्जातमदितिर्जनित्वम्। दीर्घायित्वा यबलाय वर्चसे सुप्रजात्वाय सहसा अथो जीव शरदा शतम्। ओम देहु शांति अंतरिक्षं शांति पृथ्वी शांति रोखधया शांतिर विश्वदेवा शांतिर ब्रह्म शांति सर्वं शांति शांतिरेव शांति। ओम जतो जतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो अभयन्नः पशुभ्यः सुशांतिर्भवतु। श्रीमन्महागणाधिपतये नमः। ओम विश्वानि देव सवितुर्दुरितानि परासुव जद्भद्रं तन्नयासुव जतो जतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो अभयन्नः पशुभ्यः सुशांतिर्भवतु। ओम वक्रतुंड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायणी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्रायिनो देवी दुर्गे देवी नमस्तुते। ओम गजाननं भूतगणाधिसेवितं कपित्थ जम्बू फलचारुभक्षणम् उमासुतं शोक विनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। गणेशाम्बिकाभ्यां नमः। भवानी मणिकर्णिकां ओम गणपतये नमः। गणेशाम्बिकाभ्यां नमः। आवाहयामि स्थापयामि। अब हम ज़्यादा विलंब न करते हुए संकल्प पहले कर लें, इसके बाद ही आगे बढ़ें। द्रव्य अक्षतादि पुंगी फलादि दूर्वादि आदि जलादि सामग्री लेकर पहले सबसे प्रथम संकल्प करें। जब तक संकल्प न किया जाए तब तक कोई कार्य सिद्ध नहीं होता है। इसलिए आइए मेरे साथ संकल्प में हम आ रहे हैं। ओम विष्णु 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 प्रार्थे श्री श्वेत बाराह कल्पे वैवस्वत मनवंतरे अष्टाविंशति तमे जुगे कलिजुगे कलि प्रथम चरणे जम्बुद्वीपे भारतवर्षे भरतखंडे आर्यावर्तैक देशांतर्गते पुण्य क्षेत्रे बौद्धावतारे कालयुक्त नाम संवत्सरे श्री सूर्य दक्षिणायने चंद्र उत्तरायणे महामांगल्य प्रद मासोत्तमे मासे कार्तिक मासे सुबह कृष्णपक्षे शुभे कृष्णपक्षे चतुर्दश्यां तिथौ तदुपरि अमावस्यायां तिथौ हस्ता नक्षत्रे तदुपरि चित्रा नक्षत्रे वैधृति योगे तदुपरि विस्कुंभ योगे श तथा च करणे वज्र अवदायिकाः कन्या राशि स्थिते श्रीचंद्रे शेषेषु ग्रहेषु यथा यथा राशि स्थान स्थितेषु सतसु एवं ग्रह गुण गण विशेषण विशिष्टायां शुभ पुण्य तिथौ शांडिल्य गोत्रोहं ब्रजेश्वर शर्माहं अस्मत् श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्त्यर्थं सर्वत्र जसो विजय लाभ प्राप्त्यर्थं कायिक वाचिक मानसिक सांसर्गिक सुख प्राप्त्यर्थं जन्मांक मम तथा च मम सपरिवारस्य जन्मांक चक्रांतर्गत स्थित समस्त क्रूर ग्रह पाप ग्रह रोग ग्रह दुख ग्रह दारिद्र्य ग्रह विघ्न बाधा ग्रह समनार्थं अस्मिन् दिवसे अप्राप्त लक्ष्मीश महालक्ष्मी कृपा प्राप्त्यर्थं महालक्ष्मी गणेश प्रीत्यर्थे पूजनं अहं करिष्ये। तदंगत्वेन समस्त कामना प्राप्त्यर्थं समस्त रोग व्याधि शमनार्थं दुख दारिद्र्य शमनार्थं गणेशांबिका नवग्रहादि देवता षोडशमातृकेभ्यै वसोर्धारा सर्वतो भद्रमंडल देव एकलिंग तो भद्रमंडल देव चतुर्लिंग तो भद्रमंडल देव पूजनं कलशस्थापनं च अहं करिष्ये। संकल्प प्रतिज्ञा अहं करिष्ये। ओम जजाग्रतो दूरमुदैति देवंत दूसुप्तस्य तथैवैति दूरंगम ज्योतिषा ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। तो इस प्रकार से संकल्प हो गया। संकल्प के बाद गणेशाम्बिकयो पूजन। पहले गणेश जी का पूजन कर लिया जाए। इनको प्राण प्रतिष्ठा करते हुए अक्षते लेकर इनको ध्यान करना होगा। ओम यहि रंब महेश पौत्र समस्त विघ्न उघ विनाश दक्ष मांगल्य पूजां प्रथमं प्रधानं गृहाण पूजां भगवन् नमस्ते। ओम गणानां त्वा गणपति गवामहे प्रियाणां त्वा प्रियपति गवामहे निधीनां त्वा निधिपति गवामहे वसो ममयाम जानि गर्भदमा त्वमजासि गर्भदम। सुमुख एकदंत कपिलो लंबोदर से विकटो विघ्नाशो विनायको धूम्रकेतु गणाध्यक्ष भालचंद्रो गजाननो द्वाद सहिता नामानि अपट शून्यादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे च विघ्नं तस्य न जायते। गणपतये नमः। आवाहयामि स्थापयामि गणपतये नमः। ओम हिमाद्रि तनयां देवीं वरदां शंकर प्रियां लंबोदर जननीं गौरीं आवाहयाम्यहम्। ओम भूर्भुवस्व गौर्जाय नमः आवाहयामि स्थापयामि। ओम मनो ज्योतिर्जूषता माज्यस्य बृहस्पतिर्जज्ञमिमं तन्नो तरिष्टं जज्ञं समन्धातु विश्वे देवास यमादयन्त्यामु हिम प्रतिष्ठा असि प्राणा प्रतिष्ठन्तु असि प्राणा क्षरन्तु तस्य देवत्वमार्च माचार्य माम हेतु च कश्चनः। गणेशाम्बिकाभ्यां नमः। हिरण्य वर्णां हानिं सुवर्णरजां चन्द्रां हिरण्यमयीं लक्ष्मीं जात वेदो मयावह गणेशाम्बिकाभ्यां नमः। गणपतये नमः। अब गणेश जी को स्नान कराया जाए, विशेष कुछ नहीं, आगे बढ़े हम। ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जल स्नानं समर्पयामि। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। ये जी। सिलेंडरवा भी फिर इतना सारे खा काट के रखे ना, मोमबत्तियां जला देते थे। अच्छा, गणपतये नमः। गणेशाम्बिकाभ्यां नमः। अब हम वस्त्र के लिए सूत्र वस्त्रम उपवस्त्रम समर्पयामि। गणपतये नमः। वस्त्रम उपवस्त्रम समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। वस्त्रान्ते आचमनीयं जलं समर्पयामि। श्रीखंड चंदनं दिव्यं गंधाद्यौ गंध उत्तमः विलेपनं सुराश्रेष्ठ चंदनं प्रतिगृह्यतां चंदनं समर्पयामि। ओम सिंदूरं शोभनं रक्तं सौभाग्यं सुखवर्धं सिंदूरादिभूषणं समर्पयामि। ओम त्वां गंधर्वगांगना स्वां बृहस्पति तुमोदे सोमो राजा विद्वान चक्ष्माद मुच्यत गंधं समर्पयामि। गंधं समर्पयामि। गणपतये नमः। ओम मालित्यादि सुगंधिनी मालित्यादि वै प्रभु मया हृतानि पूजार्थे पुष्पाणि पुष्पं समर्पयामि। पुष्पं समर्पयामि। ओम समीपत्रं समर्पयामि। गजाननं भूतगणाधिसेवितं कपित्थ जम्बू फलचारु भक्षणम् उमासुतं शोक विनाशकारकं नमामि विघ्नेश्वर पाद पंकजं पंकजं। ओम पुष्पं समर्पयामि। पुष्प धूप वनस्पति रसूत भूतो गंधाद्यौ सुमनोहरा आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां वनस्पति। ओम ब्राह्मणोस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य जद्वैस्य पद्मयां शूद्रो अजायतः। ओम वनस्पति रसोद्भूतो गंधाद्यौ गंड उत्तमायाग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। ओम धूपमाघ्रापयामि। वनस्पति रसोद्भूतो गंधाद्यौ गंध उत्तमः याग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। ओम वनस्पति रसोद्भूतो गंधाद्यौ सुमनोहरा आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। धूपमाघ्रापयामि। धूपमाघ्रापयामि। ओम वनस्पति रसोत भूतो गंधाद्यौ सुमनोहरा आघ्रेय सर्वदेवानां धूपोयां प्रति गृह्यतां धूपमाघ्रापयामि। धूपमाघ्रापयामि। वनस्पति रसोद्भूतो गंधाद्यौ सुमनोहरायाघ्रेय सर्वदेवानां धूपोयां प्रति गृह्यतां धूपमाघ्रापयामि। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। गणेशाम्बिकाभ्यां नमः। धूपमाघ्रापयामि। ओम धूपमाघ्रापयामि। धूपमाघ्रापयामि। ओम धूपमाघ्रापयामि। ओम धूपमाघ्रापयामि। धूपम दीपम। ओम चंद्रमा मनसो जात चक्षु सूर्यो जायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निर्जायत। दीपम दर्शयामि। ओम दीपम दर्शयामि। ओम दीपम दर्शयामि। ओम दीपम दर्शयामि। दीपम दर्शयामि। ओम आज्यं च वर्ति संयुक्तं वह्निनां योजितं मया दीपं गृहान् देवेशि त्रैलोक्यतिमिरापहं दीपं दर्शयामि। अक्षत के ऊपर अक्षत रखकर अक्षत के ऊपर दीप स्थापित कर दिया और इसी को रक्षवाहिनी दीप बनाते हुए भो दीप देव रूपस्त्वं कर्म साक्षी अविघ्न कृता जावत कर्म समाप्ति स्यात् तावत् त्वं सुस्थिरो भव। दीप ज्योतिभ्यो नमः। ये हमारे रक्षवाहिनी दीप हो गए। अब धूपम दीपम धूपम दीपम डाला हुआ। धूपम दीपम जागृति अगले नहीं क्या था इसमें। धूपम दीपम धूपम दीपम दीपांते हस्त प्रक्षालनम धूपम दीपम धूपम दीपम यथा भाग नैवेद्यम निवेदयामि। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। ओम गणेशाम्बिकाभ्यां नमः। ओम नाभ्यायासिदन्तरिक्षुगुं सुदर्शं सर्कलाखण्डखाद्यानि दधि क्षीराघृतानि च आहारं भक्ष्यभोज्यं च निवेद्यं प्रतिगृह्यतां। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। गणेशाम्बिकाभ्यां नमः। ओम या फली निर्याफला पुष्पाय पुष्पनी बृहस्पति प्रसुवस्थानो मुञ्चत्वग्ं हास। ओम फलं समर्पयामि। ओम फलं समर्पयामि। या फली निर्याय फला पुष्पाय पुष्पनी बृहस्पति प्रसुवस्थानो मुञ्चत्वग्ं हास। फलं समर्पयामि। गणपतये नमः। गणेशाम्बिकाभ्यां नमः। नैवेद्यान्ते आचमनीयम आचमनीयम पुनः आचमनीयम आचमनीयम पुनः आचमनीयम शुद्ध्याचमनीयम जलं समर्पयामि। शुद्ध्याचमनीयं जलं समर्पयामि। शुद्ध्याचमनीयं जलं समर्पयामि। ओम तांबूलम पुंगी फलम समर्पयामि। पुंगी फल महादिव्यम नागवल्ली दलैरुतम एलादि चूर्ण संयुक्तम तांबूलं प्रतिगृह्यताम तांबूलं समर्पयामि। ओम हिरण्यगर्भ समवर्तताग्रे भूतस्य जातः पत्रिकयासित सदाधार पृथ्वीद्यामुते मां कस्मै देवाय हविखा विधेम। हिरण्य दक्षिणां समर्पयामि। गणेशाम्बिकाभ्यां नमः। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्विताय नागाननाय श्रुतिजज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। गणपतये नमः। सिद्धि बुद्धि सहिताय श्रीमन महागणाधिपतये नमः। पूजिता श्री प्रसन्ना प्रसन्ना वरदा भयवं कुरु कल्याणं कुरु। कल्याणं कुरु। अब आइए हम सब सर्वप्रथम कलश स्थापना करें। गणेश पूजन के बाद कलश स्थापन करें। जब तक कलश चलिए, कलश स्थापन के पूर्व यहाँ के जमीन को, पृथ्वी को स्पर्श करें। ओम मही देव पृथ्वी च इमं यज्ञ पिप्रतानो भरिमभि। ओम भूरसि भूमिरसि दितिरसि विश्वस्य दाया। ओम भूरसि भूमिरसि विश्वस्य दाया विश्वस्य भुवनस्य धरती पृथ्वीं जक्ष पृथ्वी ग्वंग पृथ्वीं मही गुंसी। धान्यमसि धेनुहि देवन प्राणित्व ध्यानत्व व्यानत्व दीर्घामनु प्रसिद्धि त्वं देवो सविता हिरण्य पाणि प्रतिगृह्णानि चित्रन पाणिनां चक्षुषे त्वां महीनां पयोखिः सप्तधान्यं विकरेत सब ओखद संवदन्त सोमेन स्वराज्ञे जस्मै करोति ब्रह्मणा गुणराज। सप्तधान्यं विकरेत कलशोपरि सप्तधान्योपरि कलशं स्थापयेत। ओम कलशाधिष्ठातृदेवताभ्यो नमः। ओम वाजिग्र मह्यं त्वाभिशं त्वदिवा पुनरुजासास्तं दुक्षोरुधारापयस्वती पुनर्माभिस्ताद्रैः। ओम मनस्सो के तनयमान आयुखी मानो गोसुमानो अश्वेश्वरीख मानो विरानुर्ब्रह्म सदमित्वा हवामहे। कलश स्थापना कर दिया। अब कलश में इस जल पात्र में जल है, जल डाला जाए। ओम वरुणोत्तम वरुणसी मासीत। ओम वरुणाय नमः। चलिए इसमें दो अक्षर डाल दिया जाए। क्षण बदंत। ओम सर्वौषधि या औषधि पूर्व जाता देवेभ्यः सूर्यं मनन वरुणाम अग्गुं सतः दमानि सप्त च सर्वौषधियं समर्पयामि। सप्तमृतम शिवना पृथ्वी निक्षरा निवेशनी जक्षान सप्रथा। ओम गंधं ओम त्वां गंधर्वगणास्मा बृहस्पति पितोस्ते सुमो राजा विद्वान दक्षमादमुच्यत गंधं समर्पयामि। पंचरत्नानि समर्पयामि। ओम पुंगी फलम समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। ओम कांडात् कांडात् प्ररोहन्ति परुख परस्परेवानु दुर्वे प्रतनु सहस्रेण च सहस्रेण सतेन च दुर्वांकुरं समर्पयामि। कलशाधिष्ठातृ। ओम हिरण्यगर्भ समवर्तताग्रे भूतस्य जातः पत्रिकयासित सदाधार पृथिवीद्यामुते मां कस्मै देवाय हविखा विधेम। नव कलश में आम्र पल्लव ओम अम्बे अंबिके अंबालिके नमानयति कसन सप्तस्य कसुभद्रिकां कां पीलवासनिम आम्र पल्लवं समर्पयामि। आम्र पल्लवं समर्पयामि। आम्रपल्लवम समर्पयामि। अब आम्रपल्लव के ऊपर से पूर्ण पात्र ओम पूर्णादेवी परापत सुपुंडा पुंडापत वसन विक्रा शतक्रतु पूर्ण पात्रम न्यसेत। ओम पुंगी फलम या फलीन्द्रिया फला पुष्पा पुष्पनी बृहस्पति प्रस्वस्थानो मुंचत्वगं हसः। इस पर फल भी, हरा फल भी रख सकते थे, लेकिन वो समाप्त खराब हो जाएगा, इसलिए पुंगी फल ही श्रेष्ठ है, पुंगी फल रख दिया। ओम कलशाधिष्ठातृ देवताभ्यो नमः। ओम कलशोपरि ओम वैष्णवाद्यावाही देवताभ्यो नमः। ओम वरुणाद्यावाही देवताभ्यो नमः। ओम वरुणाद्यावाही देवताभ्यो नमः। ओम देव दानव संवादे मध्यमाने मोद उत्पन्नो सिदा कुंभ विश्रुत विद्रतो विष्णुना स्वयं त्वये सर्वतीर्थानि देवा सर्वे त्वयि स्थिता त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठा शिवा स्वयं त्वमेवासि विष्णु त्वं च प्रजापति आद्या वसवो रुद्रा विश्वदेवस्य पत्रिका त्वयि तिष्ठन्ति सर्वेपि यत्काम फलप्रदा प्रसादामिन्दं यज्ञं च कर्तुं मे जलोद्भव सान्निध्यं कुरु मे देव प्रसन्नो भव सर्वदा। ओम यावत् कर्म समाप्ति तावत् त्वं सन्निधो भव। ओम मनो ज्योतिर्जूस्ता माज्यस्य बृहस्पतिर्यज्ञमिमं तन्नो त्वरिष्टं यज्ञगुं समं धातु विश्वे देवा सेमाद्यन्त्यामो इं प्रतिष्ठा। कलशाधिष्ठातृ देवताभ्यो नमः। यहाँ गच्छ यहाँ तिष्ठ पूजा मम गृहाणं कुरुः। कलशाधिष्ठातृ देवताभ्यो नमः। ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जल स्नानं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। ओम सुजातो ज्योतिषा स सर्म ब्रूतमा दस्व वस्त्रम उपवस्त्रम समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। ओम यज्ञोपवीतं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। ओम श्रीखंड चंदनं दिव्यं गंधाद्यौ गंधोत्तमा विलेपनं सुराश्रेष्ठ चंदनं प्रतिगृह्यतां चंदनं समर्पयामि। ओम चंदनं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। ओम सिंदूरादिभूषणं समर्पयामि। ओम भूर्भुवस्व इदं लेपनं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। कलशाधिष्ठातृ देवताभ्यो नमः। ओम त्वां गंध ओम गंधं समर्पयामि। गंधद्वारां दुराधर्षां नित्पुष्टां करिष्यामि सर्वभूतानां तामिहोपवय श्रियम्मा गंधं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। मालित्यादि सुगंधिनी मालित्यादि वै प्रभु मया हृतानि पूजार्थे पुष्पाणि पुष्पं समर्पयामि। कलशाधिष्ठातृ देवताभ्यो नमः। कलशाधिष्ठातृ देवताभ्यो पढ़।